अथ काला निरुप्यन्ते अन्नप्राशनकर्मणः षष्ठे वाप्यष्टमे मासी पूर्णे संवत्सरेऽपि वा यथाशास्त्रं च कर्तव्यम् अन्नप्राशनकर्म हि अन्नप्राशनं कदा करणीयम् इति प्रथमतः कालः निरूप्यते। अन्नप्राशनसंस्कारस्य अयं तु कालो भवति शिशुजननानन्तरं षष्ठे मासी अथवा अष्टमे मासी अथवा शिशोः एकसंवत्सरानन्तरं शास्त्रोक्तक्रममनुसृत्य अन्नप्राशनसंस्कारः विधेयः इत्युच्यते। अत्र यमः वदति ततोऽन्नप्राशनं कार्यं षष्ठे मासि यथाविधि अष्टमे मास कर्तव्यं यदिष्टं मङ्गलं कुले। ततः अनन्तरं षष्ठे मासि शास्त्रोक्तविधिमनुसृत्य अन्नप्राशनं करणीयम् अथवा अष्टमे मासि अन्नप्राशनं भवेत्। अन्नप्राशनं वंशस्य तथा अस्माकं गृहस्य च मङ्गलादायकं भवति। तथैव सर्वेषां बन्धूनां प्रियकरं भवति अन्नप्राशनम्। अतः अथवा गृहे यत्किञ्चित् मङ्गलकार्यं भवेत् तस्मिन्नेव प्रसङ्गे तदवसरे अन्नप्राशनसंस्कारोऽपि कर्तव्यः इत्युच्यते। शङ्कः वदति संवत्सरात् प्राक् संवत्सर इत्येके इति। शङ्कऋषिः उवाच शिशोः एकसंवत्सरात् प्रागेव अन्नप्राशनं करणीयम् इति केचन वदन्ति। पुनः केचन एकवर्षानन्तरम् अन्नप्राशनं करणीयम् इति अन्ये वदन्ति इति शङ्कऋषिः उवाच। गर्गो विशेषम् अवदत् अन्नप्राशनकर्मणि। अन्नप्राशनकर्मणि गर्गाचार्यः एवं विशेषं वदति अन्नस्य प्राशनं कार्यं जातेषु दशनेषु च इति। अत्रापि यथा स्वगृह्यं व्यवस्था। यदा दशनानाम् उत्पत्तिर्भवति शिशोः तदनन्तरमेव अन्नप्राशनं करणीयम् इति गर्गाचार्यस्य मतम्। एवञ्च पूर्वोक्तक्रमेण षष्ठे मासि एकवर्षानन्तरम् अन्नप्राशनं भवति इति यन्निरूपणं कृतम् अस्माभिः। इदानीं पुनः किमुच्यते दशनानाम् अर्थात् दन्तानाम् उत्पत्त्यनन्तरम् अन्नप्राशनं करणीयम् इति अयं वदति किल। एवञ्च परस्परं विरोधः भवति इति न भाव्यम्। अतः अत्र गर्गो वदति स्वकीयेषु गृह्यसूत्रेषु यथा उक्तम् सम्प्रदायमनुसृत्य एवं करणीयम् अन्नप्राशनं करणीयम् इति ज्ञातव्यम्। अतः अत्र विरोधो नास्ति इत्युच्यते। प्राशनस्य प्रकारं च मार्कण्डेयो ब्रवीन्मुनिः देवता पुरसस्तस्य दात्युत्सङ्गगतस्य च। कुत्र करणीयं शिशोः अन्नप्राशनं कथं करणीयम् इति प्राशनस्य कश्चन प्रकारो भवति। तं प्रकारम् उवाच मार्कण्डेयः देवता पुरसस्तस्य धात्री उत्सङ्गगतस्य च इति। अनन्तरम् अलङ्कृतस्य दातव्यम् अन्नं पात्रेत काञ्चने मद्वाद्यकनकोपेतं प्राशेत् पायसन्तु तत् कृताशनमथोत्सङ्गात् धात्री बालं समुत्सृजेत् इति वर्तते। देवस्य पुरतः इदानीं धात्री इति काचित् भवति। शिशोः रक्षणार्थं शिशोः सेवार्थं पूर्वं प्रतिगृहं तत्प्रसङ्गे काचित् दात्री भवति। दात्र्याः उत्सङ्गे शिशुम् अलङ्कृत्य स्थापयेत् उपविशेत् उपाविशेत्। तत्र सुवर्णपात्रं स्वीकृत्य
सुवर्णपात्रे मधु तथा घृतं तत्र निक्षेपणीयम् अनन्तरं पायसं तत्रैव निक्षेपणीयम् एवञ्च मधु घृत युक्तं यत् पायसं वर्तते तस्य पायसस्य प्राशनं शिशोः कृते करणीयम् अन्नप्राशन अनन्तरं मातुः उत्सङ्गात् अथवा धात्र्याः उत्सङ्गात् शिशुम् अन्यः स्वीकुर्यात् इति उच्यते। एवञ्च मातुरुत्सङ्गे स्थिते सति शिशोः अन्नप्राशनं कर्तुं शक्यते तथापि अयञ्च सम्प्रदायो वर्तते। कस्मिन् नक्षत्रे अन्नप्राशनं करणीयम् शुभनक्षत्रं किम् इति चेत् नक्षत्राण्याः गर्गस्तु प्रशस्तानि अन्नभोजने दशमस्थाग्रहाः सर्वे निष्ठाश्चन्द्रो विशेषतः बालान्नभोजने नेष्टं शुभयुक्तोऽपि वृश्चिकः मीनमेषौ शुभयुतौ शस्तौ अन्ये बलाधिकाः प्रशस्ततिथि तारादिगुणमत्रैव चोदयेत्। अतः ज्योतिष्कं प्रति यद्यपि प्रष्टव्यं ज्योतिष्कः वर्तते तत्समी दैवज्ञः भवति तत्समीपं गत्वा एतत् सर्वं विचारणीयं किं नक्षत्रं वर्तते कस्मिन् नक्षत्रे अन्नप्राशनं करणीयम् इत्यादिकम् अथवा पुरोहिताः भवन्ति तत्र प्रष्टव्यम् अथवा अयं गर्गाचार्यः एव प्रशस्तनक्षत्रम् इदानीम् उपवर्णयति अन्नप्राशस्य प्रशस्तं नक्षत्रम् एतत् दशमे स्थाने एकोऽपि ग्रहः लग्नात् न भवेत् दशमे चन्द्रस्यापि स्थितिः न भवेत् शुभग्रहयुक्ते सत्यपि वृश्चिकराशौ शिशोः अन्नप्राशनं न करणीयं तत्प्रशस्तं न भवति वृश्चिकलग्ने अन्नप्राशनं न करणीयम् मीनराशौ तथा मेषराशौ यदि मेषयोः शुभग्रहयुक्तत्वं भवति तर्हि प्राशनस्य अयङ्कालः प्रशस्तो भवति तदितरराशीनां शुभग्रहाणां निरीक्षणं यदि भवति तदानीं पुनः शुभग्रहेण युक्तत्वादेव बलमागच्छति तदानीम् अन्नप्राशनं प्रशस्तं भवति प्रशस्ततिथि नक्षत्रादि विशेषगुणयुक्तं दिनं परीक्ष्य अन्नप्राशनस्य मुहूर्तः निश्चेतव्यः मुहूर्तदीपिकायाम् एवमेव उक्तम् अस्ति आदित्यसौम्या वसुतिशकरानिलाश्वि मैत्राख्य विषुवर्णोत्तरभावचित्राः बालान्नभोजनविधौ दशमे च शुद्धे छिद्रं विहाय नवमीं तिथयः शुभा स्युः इति उक्तम् अस्य अर्थः कः इति चेत् पुनर्वसु नक्षत्रं मृगशिरा नक्षत्रं धनिष्ठ पुष्य हस्त स्वाति अश्विनी अनुराधा नक्षत्रं श्रवणं शतभिषा उत्तराषाढा उत्तराभाद्रा चित्र इति 14 नक्षत्राणि सन्ति एतेषु नक्षत्रेषु तत्तद्दिनेषु एतेषु नक्षत्रेषु सत्सु अन्नप्राशनं करणीयम् तत्प्रशस्तं भवति तदुत्तमं दिनं भवति छिद्रतिथिः इति भवति छिद्रतिथिमध्ये अन्नप्राशनं न करणीयम् छिद्रतिथिं विहाय अन्यासु तिथिषु अन्नप्राशनं कर्तुं शक्यते अन्नप्राशनानन्तरं बालस्य जीविकापरीक्षाम् आह मार्कण्डेयः मार्कण्डेय ऋषिः एवं वदति
अन्नप्राशनं प्रथमतः करणीयं भवति। अनन्तरं बालस्य जीविकापरीक्षां किं कृत्वा सः उत्तरत्र जीवनं करोति, जीवनं यापयति, कम् उद्योगम् आश्रित्य तस्य उत्तरत्र जीवनं भवति इति निश्चेतुम् इदानीं काचित् परीक्षा अत्र भवति। शिशोः मार्कण्डेयः एवं वदति। कथं परीक्षा कथं क्रियते शिशोः इति चेत् तस्याग्रतोऽथ विन्यस्य शिल्पभाण्डानि सर्वशः शस्त्राणि चैव वस्त्राणि ततः पश्यत्तु लक्षणम् प्रथमं यत्पृशेत् बालस्ततो भाण्डं स्वयं तथा जीविका तस्य बालस्य तेनैव तु भविष्यति इति उक्तम्। बालकस्य शिशोः अग्रभागे नानाविध क्रीडा पदार्थान् निक्षिप्य तत्र क्रीडा सामग्रीषु मध्ये तत्र भाण्डं भवति, अन्यान्य वस्तूनि भवन्ति, पुस्तकं भवति, पात्रं भवति, आयुधं भवति, वस्त्राणि भवन्ति, अन्यान्य पात्राणि यानि उपलभ्यन्ते तानि सर्वाणि आदाय एकत्र स्थापयित्वा तत्पुरतः शिशोः उपस्थापनं करणीयम्। शिशुः उत्तरत्र गत्वा यद्वस्तु स्पृशति प्रथमतः उत्तरत्र तद्वस्तु विषयक जीविका भवति। अयन्तु तस्य उत्तरत्र जीवनमार्गो भवति इति निश्चेतुं शक्यते। एवं परीक्षां कर्तुं शक्यते। अतः बालकः यं पदार्थं प्रथमतः स्पृशति स तु पदार्थः यः कोऽपि भवतु तस्य वस्तुनः सम्बद्धं जीवनम् उत्तरत्र सः करोति। तदुपजीव्य जीवनं सः यापयति इति अस्माभिरेव निर्धारः प्रदर्शनीयः इत्युच्यते। एवम् अन्नप्राशनं सम्पन्नम्। अथ अब्दपूर्तिः इति वर्तते। अर्थात् एकसंवत्सरं यदा पूर्यते शिशोः तदनन्तरं किं करणीयम् इत्युच्यते। शिशोः वर्षवर्धन्ति इति वर्तते। अथ अब्दपूर्तिः तत्रापि पुराणम् एवं वदति। सर्वैः स्वजन्मदिवसे स्नातैर्मङ्गलवादिभिः गुरुदेवाग्निविप्राश्च पूजनीय प्रयत्नतः स्वनक्षत्रेऽपि मातरं बान्धवानपि पूजयेत्। प्रतिसंवत्सरं सम्यक् कर्तव्यश्च महोत्सवः। आबद्य कटिसूत्रं च वासः सन्नह्य नूतनम् दधि मद्वाज्य सम्मिश्रय दुर्वाग्रैस्त्र्यम्बकं यदेत् आयुष्य होमं कुर्वीत ग्रहानपि यजेत् जपेत् इति वर्तते। किं किं करणीयम् एकवत्सरान् अनन्तरं बर्थडे इति क्रियते। एतद् बर्थडे अस्माकं देशे पूर्वम् आसीत्, परन्तु अन्यैः विदेशीयैः आङ्ग्लैः यथा क्रियते तथा न करणीयम्। परन्तु प्रतिवत्सरं जन्मदिनम् इति यद्भवति तद्दिनं पूरयित्वा सम्पूर्य अनन्तरे दिने जन्मदिनस्य उत्सवः करणीयः इति शास्त्रं वदति। तदेव उच्यते अत्र। सर्वैः स्वजन्मदिवसे स्नातैर्मङ्गलवादिभिः सर्वेपि स्वजन्मदिवसे स्नानं विधाय मङ्गलकरस्नानं विधाय नूतनं वस्त्रं धृत्वा मङ्गलस्तोत्रादीन् पठित्वा मङ्गलमय वचनानि उद्गिरन्
अबद्धं मिथ्यावचनं न वक्तव्यं। तद्दिने गुरूणां देवतानाम् अग्निं ब्राह्मणान् सप्रयत्नं एतान् सर्वान् अपि पूजयेत्। स्वकीय जन्म नक्षत्र दिवसे मातापितरौ अभिवन्द्य अभिनन्द्य अनन्तरं ये ज्येष्ठाः सन्ति गृहे तान् सर्वान् अभिवादयेत्। तथा ज्येष्ठैः मातापितृभिः एवं पुत्रैः कारयितव्यम् इत्युच्यते। अथवा स्वनक्षत्रे च पितरं मातरं बान्धवानपि पूजयेत् इति अस्माभिः अत्र अध्याहारः करणीयः। प्रतिवत्सरं यदा जन्मनक्षत्रं भवति वासरस्यापि संयोगो भवति अथवा जन्मनक्षत्रस्थितिः यदा भवति तदानीं तस्मिन् दिने गृहे उत्सवः भवेत्, महोत्सवः कर्तव्यः इति उच्यते। प्रतिसंवत्सरं सम्यक् कर्तव्यश्च महोत्सवः इति वर्तते। अतः तस्मिन् दिने वर्षवर्धन्ति इति वदन्ति। आपके पास फोन आएगा तो वो आप बता देना। वर्षवर्धन्ति इति वदन्ति। वर्धन्ति उत्सवः इति उच्यते। सर्वत्रापि कर्णाटकप्रदेशेपि जन्मनक्षत्रदिनम् इति भवेत्, जन्मनक्षत्र उत्सवः इति वक्तुं शक्यते। परन्तु इदं दिनं जन्मनक्षत्रदिनं जन्मवर्धन्ति दिनम् इति वदन्ति। वर्धन्ति इति कथं वा समागतम् इति न ज्ञायते। नंबर देता हूँ। यतः वर्धते इति धातुः आत्मने नहीं, ऑटो नंबर नहीं, मैं आपको उसका नंबर, फोन नंबर देता हूँ। एवञ्च वर्धते इति वर्धमानः इति। वर्धन्ति इति कथम्? शत्रुप्रत्ययः न भवति, शानच् प्रत्ययः भवति। एवञ्च वर्तमानार्थे शत्रुशानचौ भवतः, परन्तु परस्मैपदी धातूनाम् उपरि शत्रुप्रत्ययः, आत्मनेपदी धातूनाम् उपरि शानच् प्रत्ययः भवति। वर्धमाना तिथिः भवति, वर्धन्ती तिथिः इति न भवति। तथापि सर्वत्र अयमेव प्रयोगो वर्तते। आप कहाँ पर हैं? देवो न जानाति कुतो मनुष्यः, कथं वा अयं प्रयोगः समागतः इति न ज्ञायते। अयं तु अबद्धप्रयोगः। इस्कॉन मंदिर के गेट पे खड़े हैं। एतदुच्यते तस्मिन् दिने महोत्सवः कर्तव्यश्च आबद्ध कटिसूत्रञ्च वासः सन्नह्य नूतनम् इति वर्तते। कटिसूत्रं प्रथमोत्सरानन्तरं प्रथमवर्ष समाप्त्यनन्तरं शिशोः कटिसूत्रं भवेत्। अनन्तरं नूतनवस्त्रं देयं शिशोः बालकस्य कृते अथवा बालिकायाश्च कृते। अनन्तरं दधि घृत आज्ययुक्तं दधि आ रहे हैं, एक बार चालू रखिएगा। दधि कॉल पे ये लाइन मधु घृत आप बात कर लीजिए। युक्तं आप बता दीजिए। दूर्वायुग्मं भवति। दूर्वाग्रैः त्र्यम्बकं यजेत्। दधि मध्वाद्य सम्मिश्रैः दूर्वाग्रैः त्र्यम्बकं यजेत् इति वर्तते। आयुष्य होमं कुर्वीत ग्रहानपि यजेत् जपेत्। एतदेव आयुष्य होमः इति उच्यते। तत्र मृत्युञ्जय रुद्रान्तर्गत भारतीय मुख्य प्राणान्तर्गत लक्ष्मीनरसिंहदेवम् उद्दिश्य अस्य बालकस्य दीर्घायुरस्तु, आरोग्यमस्तु, ऐश्वर्यमस्तु इत्यादि सम्प्रार्थ्य आयुष्य होमः भवेत्। आयुष्य होमं करणीयम्। नवग्रह पूजायाः व्यवस्था भवेत्।
नवग्रह जपोपि विधेयः नवग्रह होमः भवेत् इति पुराणवाक्यानां तात्पर्यं वर्तते। अतः यथानुकूलम् अस्माभिः एतत् सर्वं कर्तुं शक्यते। अथवा देवस्थानं प्रति गत्वा देवम् अभिवन्द्य तत्रैव देवस्य पञ्चामृतस्नानादिकं करणीयं कारयितव्यम्। आचार्यमुखेन कारयिष्ये इति संकल्प्य आचार्यमुखेन एतत् सर्वं देवस्थानं प्रति गत्वा कारयितुं शक्यते। एवं क्रमेण वर्षवर्धन्ती कर्तव्यनिरूपणं समाप्तम्। अनन्तरं पुनः चौलविधानं निरूप्यते। चौलविधानमित्यस्य चूडाकर्म इत्यपि शब्दः वर्तते। एवञ्च चूडाकर्म आख्यसंस्कारः उत्तरत्र निरूप्यते। तदर्थं प्रथमतः एव कालाः निरूप्यन्ते चूडाकर्मणि चोदिताः। चौलसंस्कारस्य शास्त्रे यश्च समयः विहितः तदिदानीम् उच्यते। जन्मनः आरभ्य प्रथमे वर्षे द्वितीये तृतीये अथवा पंचमे वर्षे अथवा सप्तमे वर्षे शास्त्रोक्तरीत्या चौलं कर्म कारयेत् इत्युच्यते। प्रथमाब्दे द्वितीये वा तृतीये पंचमेऽपि वा जन्मतः सप्तमे वापि चौलं कुर्यात् यथाविधि। अतः सप्तमे मासि कर्तुं शक्यते। एवं शास्त्रोक्तविधिमनुसृत्य चौलं कर्म करणीयम् इत्युच्यते। चूडाकर्म इत्यपि उच्यते। अस्यैव अपरं नामधेयम्। अत्र मनुः वदति चूडाकर्म द्विजातीनां सर्वेषामेव धर्मतः प्रथमेऽब्दे तृतीये वा कर्तव्यं श्रुतिचोदनात्। ब्राह्मणस्य क्षत्रियस्य वैश्यस्य अथवा द्विजानाम् इत्युच्यते। द्विजः कः भवति? ब्राह्मणः क्षत्रियः वैश्यः। एते त्रयः द्विजाः इत्युच्यन्ते। कुतः? द्विवारं जायते इति द्विजः। यतः एतेषां त्रयाणां वर्णानां कृते उपनयनसंस्कारः वर्तते। शिशुः मातुः गर्भात् सकाशात् प्रथमम् उत्पद्यते। प्रथमजनिः इत्युच्यते। अनन्तरं पुनः यदा उपनयनसंस्कारः भवति तदानीं तस्य द्वितीया उत्पत्तिर् इति उच्यते। अतः द्विवारं जायते इति द्विजः इत्युच्यते। अतः ब्राह्मणस्य क्षत्रियस्य वैश्यस्य च द्विजः इति व्यवहारः लोके वर्तते। अपि च संस्कृतभाषायां द्विजशब्दप्रयोगः कुत्र वर्तते? पक्षिषु द्विजशब्दप्रयोगः वर्तते। यतः गर्भात् पक्षिगर्भात् अण्डरूपेण बहिरागच्छति प्रथमतः। अनन्तरम् अण्डं भित्त्वा पुनः शिशुः आगच्छति। अतः पक्षिणां द्विजः इति नामधेयं वर्तते। अपि च अस्माकं मुखे सन्ति किल, तेषां द्विज इति नामधेयं। यतः द्विवारं जायते, एकवारं दन्ताः पतिताः भवन्ति, अनन्तरं पुनः उत्पद्यन्ते। अतः द्विवारं जनिः वर्तते इति दृष्ट्या दन्तानामपि द्विज इति नामधेयं प्रसिद्धम्। एवञ्च चूडाकर्म द्विजातीनां सर्वेषामेव धर्मतः इति उक्तम्। ब्राह्मणक्षत्रियवैश्यानां द्विजानां सर्वेषां कुलधर्मम् अनुसृत्य प्रथमे वर्षे अथवा तृतीये वर्षे वेदविधिमनुसृत्य
चौलं कर्म कारयितव्यं चौलं कर्म कुर्यात् इति स्मृतौ एतदुक्तम् द्विजातीनाम् इत्युक्तत्वात् शूद्राणां कृते चौलं कर्म नास्ति इति ज्ञायते चूडाकर्म इत्यस्य अर्थः कः इति चेत् शिखाधारणम् एव चूडाकर्म इत्युच्यते अयमेव कश्चन संस्कारः अतः चूडाकर्म इति नामधेयं तस्य धर्मतः इति वर्तते धर्मतः इत्यस्य अर्थः कः इति चेत् कुलधर्म तत्तत् कुलधर्मम् अनुसृत्य कुलधर्मानुसारेण चौलविधिः करणीयः विधिविधाने पुनः कश्चन व्यत्यासोऽपि भवति शिखायाः स्थापनम् इत्येव वर्तते परन्तु शिखायाः शिरसि मध्ये कुत्र स्थापनम् पृष्ठभागे वा मध्यभागे वा इत्यादि क्रियायां पुनः तत्तत् कुलदेवताम् अनुसृत्य कश्चन व्यत्यासः दृश्यते अतः सम्प्रदायमनुसृत्य तैः चूडासंस्कारः करणीयः इति वदन्ति चूडाकर्म द्विजातीनां सर्वेषामेव धर्मतः प्रथमेऽब्दे तृतीये वा कर्तव्यं श्रुतिचोदनात् शङ्कः वदति इदानीं तृतीये वर्षे चूडाकर्म पञ्चमे वा इति शङ्कर्षिः वदति तृतीये वर्षे कर्तुं शक्यते अथवा पञ्चमे वर्षेऽपि कर्तुं शक्यते गर्गः वदति तृतीये पञ्चमे वा सप्तमे जन्मतः शिशोः जन्मतः तृतीये पञ्चमे सप्तमे वर्षेऽपि कर्तुं शक्यते गर्भाद्वा चौलकं कुर्यात् इति प्राह पितामहः अथवा पितामहः ब्रह्मा चतुर्मुखब्रह्मा वदति इत्यपि उच्यते किमुच्यते चतुर्मुखब्रह्मणा गर्भाद्वा चौलकं कुर्यात् कदा तृतीये पञ्चमे सप्तमे शिशोः जन्मतः तृतीये पञ्चमे सप्तमे चौलकं कुर्यात् चौलकं कर्म गर्भाद्वा चौलकं कर्म कुर्यात् इति पितामहोऽपि उक्तवान् याज्ञवल्क्यः विशेषं तु चूडाकर्मणि चाब्रवीत् याज्ञवल्क्यः विशेषं चूडाकर्मणि विशेषम् आह चूडाकार्या यथा कुलम् इति कुलवृद्धाः यथा कुर्वन्ति तथा कर्तव्यम् इत्यर्थः कुलवृद्धानां वचनमनुसृत्य कुलवृद्धैः पूर्वं यथा आचरितं तद्वदेव इदानीमपि आचरणीयम् इत्युच्यते अत्रापि यथा गृह्यं व्यवस्था गृह्यसूत्रम् इति भिन्नं भिन्नं भवति अतः तत्तत् कुलधर्मम् अनुसृत्य व्यवस्था करणीया इत्युच्यते यथाविधि च कर्तव्यं चूडाकर्म उत्तरायणे इति उक्तं गृह्ये गृह्ये किमुक्तम् उदगयन आपूर्यमाणपक्षे पुण्याहे चूडाकर्म इति उत्तरायणे शास्त्रमनुसृत्य चौलसंस्कारः करणीयः गृह्यसूत्रे पुनः उत्तरायणे शुक्लपक्षे मंगले दिवसे चौलसंस्कारः करणीयः इति उक्तम् गृह्ये व्यासः किं वदति शुभानि वृक्षाणि चूडाकर्मणि चाब्रवीत् अश्विनी श्रवणः स्वाति चित्रा पुष्य पुनर्वसु धनिष्ठा रेवती ज्येष्ठा मृगहस्तेषु कारयेत् व्यासः चौलसंस्कारस्य शुभनक्षत्राणि निरूपयति अश्विनी श्रवणं स्वातिः चित्रा पुष्यः पुनर्वसुः धनिष्ठा रेवती ज्येष्ठा मृगशिरः हस्तानक्षत्रम् एतेषु नक्षत्रेषु चौलाक्यसंस्कारः करणीयः इति व्यासस्य वाक्यस्य तात्पर्यम् तथापि निषिद्धान्यप्याः स एवाह
व्यास एव निषिद्धनक्षत्राणां पट्टिकां प्रयच्छते अस्माकं नक्षत्रेषु न कुर्वीत यस्मिन् जातो भवेन्नरः यस्मिन् नक्षत्रे बालकस्य जन्म भवति तस्मिन् नक्षत्रे चूडाकर्म तस्य शिशोः न करणीयम् न प्रोष्ठपदयोः कार्यं नैवाग्नेये च भारत इति उक्तम् अनन्तरम् उच्यते निषिद्धं तत् यस्मिन् नक्षत्रे समुत्पन्नः तन्नक्षत्रं विहाय चौलकर्म करणीयम् पूर्वा भाद्रपद नक्षत्राणि कृत्तिका नक्षत्रं विहाय पाड्यतिथिः रिक्ततिथिः इति वर्तते विष्टियोगः इति योगे वर्तते एतत् सर्वं त्यक्त्वा शनिवारं त्यक्त्वा भानुवारं त्यक्त्वा मंगलवासरं त्यक्त्वा रात्रिमपि त्यक्त्वा यदा सूर्यप्रकाशते प्रातःकाले तदानीं योग्ये दिने चूडाकर्म चौलसंस्कारः करणीयः अत्र यमो विशेषमाह मूञ्जीबन्धनकाले तु चौलकर्म यदा भवेत् न कालतिथिर्क्षादिदोषोऽस्तीति च स्वब्रवीत् सूनोश्चौलं न कर्तव्यं माता स्यात् गर्भिणी यदि इत्यपि उच्यते एतस्मिन् विषये यम इति स्मृतिकारः विशेषविषयं वदति मौञ्जीबन्धनकाले एव चौलकर्म करणीयम् तदानीं तिथिं नक्षत्रादिकं कालदोषं न परिगणनीयम् इति व्यासः वदति अतः एवं बालकस्य माता यदि गर्भिणी भवति अन्तर्पत्नी भवति पिता वर्तते तदानीं पिता स्वपुत्रस्य चौलसंस्कारं न कारयेत् अत्र गर्गः वदति पुत्रचूडा कृतो माता यदि सा गर्भिणी भवेत् शस्त्रेण मृत्युमाप्नोति तस्माच्चौलं विवर्जयेत् गर्गाचार्योऽपि एतदेव वदति किं वदति यदा शिशोः चौलसंस्कारः भवति एतेषु दिवसेषु न करणीयम् यदि माता गर्भिणी भवति पुत्रस्य चौलं कर्म त्यजेत् न करणीयम् अनन्तरं यदि तस्मिन्नेव काले चौलं कर्म यदि क्रियते तर्हि यं शिशुं स्वीकृत्य चौलकर्म अस्माभिराचरितं तस्य शिशोः शस्त्रेण मरणं जायते इति वर्तते अतः उत्तमतिथौ उत्तमनक्षत्रे चौलं कर्म करणीयम् इत्युक्तम् गर्गः एवं वदति एतस्यापवादं तु नारो मुनिरब्रवीत् नारदमुनिः एतावत्पर्यन्तं यन्न करणीयम् इत्यादिकम् अस्माभिः उक्तम् नारदः मुनिः एतस्य अपवादं वदति येन स्यैवापवादं तु प्रब्रवीन्नारदो मुनिः सूनोर्मातर्गर्भिण्यां चूडाकर्म न कारयेत् पञ्चाब्दात् प्रागर्तोर्ध्वं प्राग् अथ ऊर्ध्वं तु गर्भिण्यामपि कारयेत् अस्य अपवादं नारदः एवं वदति यदा बालकस्य 5 वर्ष भवति तत्पूर्वं यदि माता गर्भिणी भवति अन्तर्पत्नी भवति तदानीं चौलसंस्कारः न करणीयः अर्थात् 5 वर्षानन्तरम् अपि यदि माता गर्भिणी भवति गर्भिणी तत्समये पुनः चौलाक्यसंस्कारः न करणीयः इत्युच्यते यदि कालः अतीतो भवति चौलसंस्कारस्य कालः
एवम् आलोच्यमाने अतीतो भवति इति यदि प्रश्नः भवति सन्देहो भवति तदानीमपि चौलं कर्म कर्तुं शक्यते अनिवार्यतया इत्युच्यते। ऋषिभेदेन लौगाक्षिः चूडानियममब्रवीत्। लौगाक्षि इति कश्चन स्मृतिकारः ऋषिभेदेन चूडानियमम् एवं वदति। वसिष्ठगोत्रोत्पन्नानां शिरसः दक्षिणे भागे शिखा भवेत्। भरद्वाजगोत्राणां पुनः शिरसः वामभागे शिखा भवेत्। अत्रिगोत्रं तथा काश्यपगोत्राणां कृते शिरसः उभयभागेष्वपि शिखा भवेत्, अर्थात् शिखाद्वयं भवेत्। भृगुगोत्रोत्पन्नानां भार्गवगोत्रोत्पन्नानां शिरसि यत्र कुत्रापि तत्र शिखायाः स्थापनं समीचीनतया स्थापनं भवेत् प्रथममथोक्तरीत्या। केचन एवं वदन्ति शिखा कियत् भवेत् इति विचारः भवति। हयः वर्तते, तुरङ्गमः वर्तते, तुरङ्गमस्य बालः भवति, वालः इत्युच्यते। यावत् भवति तावत् शिखां धारयेत् इति सः वदति। केचन पुनः शिरसः मध्यभागेऽपि शिखां धारयितुं शक्यते इति वदन्ति। अन्ये पुनः मङ्गलकार्यार्थं किञ्चित् शिखां स्वीकृत्य इति कर्म करणीयम् इति वदन्ति। अत्र पुनः तत्तत्कुलसम्प्रदायमनुसृत्य व्यवस्था विधेया इत्युच्यते। एतस्मिन् वाक्ये अत्र कुमुजा इति पदं वर्तते। कुमुजा इत्यस्य अर्थः कः न ज्ञायते। अतः स्वयम् आचार्यः लिखति कमुजा केशपङ्क्तिः। कमुजा इत्यस्य केशपङ्क्तिः इत्यर्थः। कमुजा इत्यस्य अर्थः कः केशानां पङ्क्तिः, सरणिः इत्यर्थः। मङ्गलार्थशिखिनः अन्ये इति वाक्यस्य इतरे किं वदन्ति मङ्गलार्थम् इति वदन्ति। अतः यत्र कुत्रापि शिखा अल्पीयसी शिखा भवेत् इति वदन्ति। अत्र जन्मप्रभृति वर्षसंख्या वेदितव्या। जन्मनो अधितृतीये वर्षे चौलं पुनर्वसोः इत्यापस्तम्भस्मरणात्। आपस्तम्भः किं वदति इति चेत् एकं प्रथमः, द्वितीयः, तृतीयः, पञ्चमः इति वर्षमनुसृत्य जननकालनं यदा भवति तद् परिशील्य तदानीं चूडकर्म करणीयम्। आपस्तम्भः जन्मनः अधितृतीये वर्षे चौलं पुनर्वसोः इत्युक्तत्वात् अयं विषयः ज्ञायते। अधितृतीये इत्यस्य अर्थः कः इति चेत् यदा सार्धत्रिवर्षं भवति तदा इत्यर्थः। पुनर्वसुनक्षत्रे चौलं करणीयं, चौलकर्म भवेत् इति आपस्तम्भस्मृतौ उक्तम्। एतस्मिन् विषये पुनः स्वस्वशाखाम् अनुसृत्य व्यवस्था विधेया इत्युच्यते। इति चूडाकर्म समाप्तं। हरये नमः। आचार्य प्रश्नः प्रष्टुं शक्यते।